नमो नमः। संस्कृत मंजरी यूट्यूब चैनल पर आप सबका स्वागत है। आज हम यूजीसी नेट संस्कृत 25 कोड के लिए प्रश्नोत्तर करेंगे। तो चलिए शुरू करते हैं। पहला प्रश्न है, ऋग्वेदीय षष्ठमण्डलस्य ऋषिः वर्तते भरद्वाजः। पोत्ता नाम्ना ऋत्विक् कस्य गणस्य वर्तते? ब्रह्मगणस्य। दर्शपौर्णमास्येष्टियागे प्रयाजानां संख्या विद्यते 5। ऋक्संहितायाः समुपलब्धेषु भाष्येषु प्रथमो भाष्यकारः वर्तते। प्रथम भाष्यकार है स्कंदस्वामी। वैदिक स्वर प्रक्रियायाः वृत्तिकारः कः? भट्टोजी दीक्षितः। ब्राह्मणसर्वस्व नामकं वेदभाष्यं केन विरचितं? हलायुध। वाक्सूक्तं ऋग्वेदस्य कस्मिन् मण्डले विद्यते? दशममण्डले। ऋग्वेदसंहितायाः आङ्ग्लपद्यानुवादकः वैदेशिकः विद्वान् वर्तते? आर्.टी.एच्. ग्रिफिथ्। सामविकाराः परिगणिताः सन्ति। सामविकार 6 प्रकार के होते हैं। पदक्रम सदन नामकं भाष्यं कस्य प्रातिशाख्यस्य विद्यते? पदक्रम सदन नामकं भाष्यं कस्य प्रातिशाख्यस्य विद्यते? तैत्तरीय प्रातिशाख्यस्य। पाणिनीयशिक्षायां कति श्लोकाः सन्ति? पाणिनीय शिक्षा में 60 श्लोक है। इष्ट प्राप्य अनिष्ट परिहाराय यः अलौकिकम् उपायं यो ग्रन्थो वेदयति स वेदः इति लक्षणं कस्य? सायणस्य। बाधूलशुल्वसूत्रं केन वेदेन सम्बद्धम् अस्ति? यजुर्वेदेन सह सम्बन्धः अस्ति। यास्कीयनिरुक्तग्रन्थे काण्डानि विद्यन्ते। यास्कीयनिरुक्तग्रन्थे काण्डानि विद्यन्ते 3 काण्ड है। सा च त्रिविधा विधात्री अविधात्री विनियोक्त्री च इत्यत्र सा का? सा श्रुति। श्रुति 3 भागों में विभक्त है, विधात्री अविधात्री और विनियोक्त्री। अथातो ब्रह्म जिज्ञासा इत्यत्र अथ शब्द कस्मिन् अर्थे अस्ति? आनन्तर्यार्थे अस्ति। वाप्यस्य पक्षधर्मत्वादिः इति किम्? इति परामर्शः। सर्वं शून्यम् इति केन बौद्धसम्प्रदायेन स्वीकृतं? माध्यमिक। तर्कसंग्रहानुसारं संस्कारमात्रजनकं ज्ञानमस्ति स्मृति। अभिज्ञानशाकुन्तलं षष्ठङ्कगतः धीवरवृत्तान्तः कस्य उदाहरणं भवति? प्रवेशकस्य उदाहरणं भवति। ऋग्वेदीय नासदीयसूक्तस्य ऋषिः अस्ति परमेष्टि प्रजापति। कौटिल्यानुसारं त्रयीं के संवरणमात्रं मन्यते? कौटिल्यानुसारं त्रयीं के संवरणमात्रं मन्यन्ते? बृहस्पति। मनुसंहितानुसारं सचिवानां संख्या भवेत्? मनुसंहितानुसारं सचिवानां संख्या भवेत् 7, 8 वा। रघुवंशस्य 14 सर्गस्य नाम किम्? रघुवंशस्य 14 सर्गस्य नाम सीतापरित्यागः।
अखण्डेषु करणेषु फलावचः कस्य अलङ्कारस्य लक्षणं विशेषोक्ति प्रशंसात् उन्मुखीकरणं दशरूपके कस्य लक्षणं भवति प्ररोचनायाः स्फोटः भेदवान् कथं प्रतीयते नादस्य क्रमजन्मत्वात् न्यायसिद्धान्तमुक्तावल्यां साध्यशून्यो यत्र पक्षस्तशौ कः उदाहृतः बाधः वक्रोक्तिजीवितानुसारं कवि व्यापार वक्रत्व प्रकाराः कति सम्भवति षड् काव्यप्रकाशानुसारं शृङ्गारे धृतिकारणम् आह्लादकत्वं कस्य काव्यप्रकाशानुसारं शृङ्गारे धृतिकारणम् आह्लादकत्वं कस्य माधुर्यम् पंडितराज जगन्नाथमते काव्यस्य कति भेदाः स्वीकृताः 4 भेद वैतान सौत्रसूत्रम केन वेदेन सह संबंधम अस्ति वैतान सौत्रसूत्र अथर्ववेद के साथ संबंध है पुरुरवा उर्वशी सूक्ते कति मंत्राः सन्ति पुरुरवा उर्वशी सूक्त में 18 मंत्र है अधिवसति वैकुंठम हरिः इत्यत्र कर्मसंज्ञा विधायकं सूत्रं किमस्ति अधिवसति वैकुंठम हरिः उपानृत्यं वशः अधिगोपम् इत्यत्र अवैभावसमासः कस्मिन् अर्थे भवति विभक्ति अर्थे निमित्तात् कर्मयोगे इत्यत्र योग शब्दस्य भट्टोजी दीक्षित मते को अर्थः संयोगो समवाय संबंध अधिरामे भूः इत्यत्र अधि शब्दस्य कर्म प्रवचनीय संज्ञा विधायक सूत्रम किम अस्ति अधिरामे भू यहाँ पे अधि शब्द का कर्म प्रवचनीय संज्ञा विधायक सूत्र कौन सी है अधिरीश्वरे संस्कृत भाषा कीदृशी अस्ति श्लिष्ट योगात्मक ग्रीक भाषा कस्य भाषा परिवारस्य भाषा अस्ति ग्रीक भाषा भारोपीय भाषा परिवार का भाषा है मृत्पिंडः घटस्य कीदृशं कारणम् उच्यते समवायिकरणम् उच्यते विश्वनाथमतानुसारं वीररसः कतिविधः विश्वनाथ के मत में वीररस 4 प्रकार का है अंग्रेजी भाषायाः संबंधः कया भाषाशाखया अस्ति अंग्रेजी भाषा का संबंध जर्मनिक भाषा शाखा के साथ है शूड नपुंसकस्य इति सूत्रेण का संज्ञा क्रियते शूड नपुंसकस्य सूत्र सर्वनाम स्थान संज्ञा विधायक सूत्र है सानुमत्याः उपाख्यानम् अभिज्ञान शाकुन्तले कस्मिन् अंके अस्ति 6 अंके अस्ति विश्वनाथमते हास्यं कतिविधं भवति विश्वनाथ के मत में हास्य 6 प्रकार का है जतुकर्णिपुत्रः भवति भवभूतिः वैदिक ग्रामर इत्याख्यस्य ग्रंथस्य प्रणेता कः वैदिक ग्रामर लिखा है मैकडोनल ने नियतवाच्ययुक्तयो नियतानुपूर्वा भवति इति कथनं वर्तते कौश्चस्य शिवसंकल्पसूक्तं माध्यन्दिनसंहितायां कस्मिन् अध्याये समुपलभ्यते शिवसंकल्पसूक्तं माध्यन्दिनसंहितायां कस्मिन् अध्याये समुपलभ्यन्ते 34वें अध्याय में हिब्रू भाषा कस्य भाषा परिवारस्य भाषा अस्ति
हिब्रू भाषा सामी हामी भाषा परिवार का भाषा है। बान्तु परिवारः कस्य खण्डस्य भाषापरिवारोऽस्ति? बान्तु परिवार अफ्रीका खंड का भाषा परिवार है बान्तु। अर्थसंग्रहानुसारं शब्दसामर्थ्यम् इत्यनेन कथमं प्रमाणं लक्षितं? लिङ्गं। शब्दसामर्थ्यं लिङ्गम्। साध्यशून्य यत्र पक्षः सः कीदृशो हेत्वाभासः? बाधः। जीवब्रह्मैक्यं शुद्धचैतन्यं प्रमेयम् इत्ययम् अनुबन्धः कथमः विषयः? अतत्त्वत अन्यथा प्रथा विवर्तः उच्यते। वेणीसंहारे दुर्योधनस्य कञ्चुकी भवति विनयन्धरः। काव्यप्रकाशे उपमान उपमेयोः अभेदे अयमलङ्कारः भवति रूपकम्। कौटिल्य अर्थशास्त्रे सर्वविद्यानां प्रदीपः सर्वकर्माणाम् उपायः सर्वधर्माणाम् आश्रयः भवति आन्वीक्षिकी विद्या। श्रीमद्भगवद्गीतायां कर्मयोगः कथमोऽध्यायः? तृतीय अध्यायः। जन्माद्यस्य यतः इत्यस्मिन् सूत्रे यतः पदेन किमभिधीयते ब्रह्म। प्रतिहर्ता ऋत्विक् कस्य गणस्य विद्यते? उद्गातृगणस्य।